सचात्र प्रस्ताव भक्तावोपासनीये प्राणे प्रश्नोपदेश रूपयोर उपक्रम उपसंहारयोः श्रवणेन विवक्षितार्थतया अवसीयत इति तेन प्राणशब्दः चेतन विशेषवाची तावत् निर्धार्यते। अन्न शब्दोऽपि तेन तथा निर्धार्यते चेद अन्नाभिमानी देवता परोऽस्तु। तेन प्राणशब्दोऽपि यद्यपि प्राणाभिमानी देवता परो वक्तुं शक्यते, तो प्राणशब्दः एव चेतनपदवाची निर्धार्यते अन्नपदं नहि इति कथं प्राप्यते? तथा यत्र परमेश्वरपरत्वमेव तस्य युक्तं वाक्यशेषस्य स्वरसो असंकुचित सर्वभूतसन्निवेशनोद्गम उद्गमननिरपेक्ष आधारवरस्य स्वतः तत्र संभवात्। प्राणबन्धनं हि सौम्य मनः प्राणस्य प्राणम् इति श्रुतिः। प्राणबन्धनं हि सौम्य इत्यत्र मनसः प्राणसम्बन्धात् इति क्वचित् प्राणशब्दस्य प्राणाभिमानी देवता परः वक्तुं शक्यते। तत्र प्रतरदनाधिकरणे कौशितिकी उपनिषदि प्राणशब्दस्य अभिमानी देवता इंद्रः मन्यते। अन्यत्र तु श्रोत्राद् वायुश्च प्राणश्च मुखात् किं वर्तते भोवि भट्टजी? जी हाँ, श्रोत्राद्वा इष्टपुराणश्च मोक्षादग्निरजायत। श्रोत्राद् वायुः प्राणश्च, तत्र वायुः चकारेण प्राणः वायुः इत्यनयोः किञ्चित् पार्थक्यं वर्तते। तत्र एवं मोहनीयं यत् भौतवायुः प्राणः न भवति, प्राण इति पदेन प्राणाभिमानी देवता एव अभिप्रियते। प्राणाभिमानी देवता एव निर्दिश्यते। प्राणाभिमानी देवता कौशिकपेरी ब्राह्मणे प्रतरदनाधिकरणे इंद्र एव। इन्द्रस्यैव प्राणाभिमानित्वं तत्र स्वीकृतम्। अत एव प्राणसंवादादिषु प्राणाभिमानिनी प्रयुक्तः। यथा यत्र परमेश्वरपरत्वमेव तस्य युक्तं, तो प्राणाभिमानी देवता विशेषः कश्चित् परमकारणः तस्य जगज्जन्मादि हेतुत्वं न भवितुमर्हति। कथं? देवता तो स्वयं सृष्टाः, सृष्ट्यन्तर्भूताः। वाक्यशेषस्य स्वरसतो असंकुचित सर्वभूत संवेशन उद्गमन निरपेक्षाधारपरस्य स्वतः तत्र संभव। अस्मिन् वाक्यशेषः किम्? आत्मन आकाशः सम्भूतः यद्वा प्राणाध्येव खलु इमानि भूतानि जायन्ते इत्यादि अस्मिन् वाक्यशेषः वाक्यशेषस्य स्वरसतो असंकुचित सर्वभूत सन्निवेशः। तत्र स्वतः स्वरसतो स्वतः प्राणवायुः असंकुचितः व्यापकः। मतलब आकाशवत् एव प्राणवायोरपि व्यापकत्वं। सर्व आकाशः वायुः सर्वगो महान् सर्वत्र व्यापकत्वात् आकाश स्वरसतोऽपि स्वरसतो तस्य वायोः व्यापनं गुणः खलु तद्व्यापकेनैव तत् गुणत्वेन स्वरसतु असंकुचित सर्वभूत सन्निवेश उद्गमन निरपेक्ष भूतानां सन्निवेशः प्रलयावासात् प्रयन्ति विसंविशन्ति और उद्गमः येन यतो वायुमानि प्राणादेव खलुवान् भूतानि जायन्ते इति उद्गमः वा स्यात् तत् नैरपेक्षेण आधारपरस्य स्वतः तत्र संभवात्। तत्र किं न्यायः भवति? ध्वांशवान् देवदत्तगृहं तदस्य गृहे तत् केवलं लक्षणया एव भवति। तत्र स्वरूपलक्षणया न यत् तटस्थलक्षणया यत्र ध्वांसः काकः उपविष्टः तद्भवति दैवदत्तस्य गृहं। तो यदानीं काकः उड्डीनः गतः तदानीं देवदत्तस्य गृहं न भवति इति न। एवमेव यः अपि
इदानीं प्राणादेव भूतानि जायन्ते प्राणेन प्राणेन जीवन्ति प्राणम् अभिसंविशन्ति तदानीव प्राणस्य परम जगत् तत्र प्राणस्येषु सत्सु जगज्जन्मादि हेतुत्वे सति वा असति वा प्राणस्य ब्रह्मात्मकत्वं यावत् यथावत् भवति प्राणाभिमानी देवतायां संकुचितार्थस्य तस्य प्राणवायुगतः तदर्थारूपणेनैव आरोपणेन समर्थनीयत्वात् प्राणाभिमानी देवतायाम् अत्र प्राणाभिमानी इत्यनेन चैतन्यम् एव तत्र चैतन्यम् एव ईक्षत्यादिकरणे ता आप ईक्षत इत्यादिवत् वायु अन्तर्यामी हि वायुतत्त्वे प्रविष्टः वायुभूते वायुयि प्रविष्टः अन्तर्यामिणः तत्र जगज्जनमादिहेतुत्वं यावत्सु सिद्ध्यति एव तो एवमेव प्राणाभिमानी देवतायां संकुचितार्थस्य तस्य प्राणवायुगत तदर्थारोपणेन समर्थनीयत्वात् नैयन्नवाक्यशेष अत्र किं शङ्का किं वर्तते यदि प्राणवायोः एव चैतन्यत्वं तत् स्वीक्रियते प्राणाभिमानिनः तर्हि अन्नस्य अन्नाभिमानिनः परमत्वे का बाधा अन्नाभिमानिनः परमत्वे कापि बाधा नास्ति तो नवा न हि अन्नवाक्यशेषः तदभिमानी देवतां विना चेतनान्तरे कथमप्ये अन्वयम् अलभमानः तस्याम् अन्नगतः तदर्थारूपेण समर्थिता इत्यत्र गत्यन्तरसम्भवे अपि अन्यदीय आरोपसमाश्रयणीयः नवा गत्यन्तररहितयोः अन्नादि इति अन्न आदित्यवाक्यशेषयोः सर्वशब्दस्य संकोचः तत्र सर्वशब्दः सर्वाणि भूतानि प्राणाद्धेव सर्वाणि भूतानि आकाशाद्धेव सर्वाणि भूतानि तत्र सर्वशब्दस्य अत्र संकोचः प्राप्यते इति शङ्का चेत् तन्न कुतः कृत इति असंकोच संभवेति अत्र संकोचः कल्पनीयम् असंकोच संभवी तत्र संकोचाभावः अपि सिद्ध्यति येषां तत् अभिमानिनी देवतायाः संकोचाभावात् यद्वा जगज्जन्मादि हेतुत्वाभावात् हेतुत्वे असति अपि अस्य व्यापकत्वं किं तत्र किम् उक्तं स्वरसतो असंकुचित सर्वभूत स्वरसतो असंकुचितत्वात् नापि अन्नवाक्यशेषे अवधारणस्य स्वारसिकम् अन्योन्ययोगव्यवच्छेदकत्वं त्यक्त्वा भिन्नक्रमत्वेन आश्रितम् इत्यत्रापि तथा आश्रयणीयम् वाक्यशेषः किम् वाक्यशेषः अत्र तदभिमानि देवतां विनापि चेतनानन्तरे तस्य किं भवति जगज्जन्मादि हेतुत्वं भवति प्रायपाठस्तु स्थानप्रमाणरूपो लिङ्गवाक्यो अत्र न नियामकः यत्तु संवेशन उद्गमनयोः स्थितिप्रवृत्तिरूपत्वे स्वापप्रबोधरूपत्वे वा सर्वशब्दसंकोचो नाश्रयणीयः इति तन्न संवेश स्पष्टं भवति संवेशः भवि नास्ति नास्ति संवेशः भवति प्रलयः यस्मिन् प्रयन्नपि संविशन्ति संवेश अपरः किम् उद्गमः इमानि भूतानि जायन्ते इति पदेन उद्गमः संवेशपदः प्रलयः यत्तु संवेशनोद्गमनयोः
स्थितिप्रवृत्तिरूपत्वे स्वापप्रबोधरूपत्वे वा सर्वशब्दसङ्कोचो नाशयनीय इति तन्न स्थितिप्रवृत्त्यादीनां प्रतिदेहव्यवस्थिता प्रमाणविशेषाधीनत्वेन। ओ शिवं मणिजी, जी स्वामिचरण। कोपलयितग्रन्थः वर्तते, इदानीं बहिरेव स्थितः। अस्ति स्वामिचरणः। ग्रन्थम् उद्घाट्यताम्। द्वित्रासु अधीयत्सु विचारः सम्यक् भवति। कथं भगवन्? जी नो मा कर्मभाग। एवं आचार्य। असंकुचित सकल चेतना चेतन रूप सर्व कारणत्वस्य प्राणे सर्वशरीरे परमेश्वर एव संभवा। यद्यपि एतेषां जगज्जनवादि हेतुत्वं वर्तते, किन्तु तत्स्वातन्त्र्येण न भवितुमर्हति। अतएव तदधिष्ठितस्य परमात्मनः एव, अत्र परमात्मा इति उक्ते सति ब्रह्मण एव जगज्जनवादि हेतुत्वम् आपात्तः सिद्ध्यति, प्राणस्य आकाशस्य वा स्वातन्त्र्येण नहि। तो अत्र प्राणस्यापि अत्र यः लिङ्गसूत्रा एक प्राणः किं भवति? सूत्रात्मा। सूत्रात्मा तत् लिङ्गशरीराभिमानी भवति लिङ्गशरीरम्, और ब्रह्मांड व्यापकः लिङ्गशरीरं व्याप्य सूत्रात्मा तिष्ठति। तस्यापि जगज्जन्म हेतुत्वम् अत्र निरस्तं, स्वातन्त्र्येण निरस्तं। यतोहि तत्रापि जन्म एव हेतुत्वं, तस्मिन् न प्रविलीयते। प्राणस्य प्राणः, श्रोत्रस्य श्रोत्रं, चक्षुषश्चक्षुः, श्रोत्रस्य श्रोत्रं, तदु प्राणस्य प्राणः इति तल्वकारश्रुतिः। तत्र प्राणस्य प्राणः इति उक्ते प्राणस्य प्राणनक्रिया, तत्र प्राणस्य प्राणे अन्तर्यामितया अवच्छिन्नस्य ब्रह्मणा एव तावत् भवति जगज्जन्मादि हेतु। असंकुचित सकल चेतना चेतन रूप सर्वभूत कारणत्वस्य प्राणे सर्वशरीरे परमेश्वर एव संभवात्। प्राण अत्र परमेश्वर इति पाठभेदः वर्तते। अत्र परमेश्वर इव असंभवात्, परमेश्वर इव यथा परमेश्वरे संभवति तथैव प्राणादिषु आकाशे वा जगज्जन्मादि हेतुत्वं न संभवति। प्रायपाठस्तु स्थान प्रमाण रूपो लिंगवाक्यो अत्र न नियामकः। यत्तु संवेशोनुद्गम इति जातं संभवति सर्व स्थिति प्रवृत्त्यादीनां प्रतिदेह व्यवस्थित प्राणविशेषाधीनत्वेन एकत्र तत्तत् सर्वभूत संवेशन उद्गमन हेतुत्वालाभात्। यत्तु अत्र पुनः अस्य अत्र पुनः शंका क्रियते संवेशन उद्गमनयोः स्थिति प्रवृत्ति रूपत्वे। यदि असति उद्गमनं स्थितिः न भवति, स्थितेरभावात् संवेशनं न भवति, संवेशः न भवति, स्वाप प्रबोध रूपे वा सर्वशब्द संकोचो नाश्रयणीयः। तो ये सर्वाणि भूतानि जायन्ते इति अत्र सर्वशब्दस्य संकोचः किं भवति? यत्तु संवेदन उद्गमनयोः सर्वशब्द संकोचो नाश्रयणीयः इति तन्न स्थितिप्रवृत्त्यादीनां प्रतिदेह व्यवस्थित प्राणविशेषाधीनत्वेन एकत्र ततः सर्वभूत संवेशनोद्गमन हेतुत्वालाभात्। तो स्थितिप्रवृत्तिदानं प्रतिदेह व्यष्टिशरीरेषु व्यवस्थित प्राणविशेष अधीनत्वं भवति। यदि स्थितिः नाम तत्र यदि संवेशः नाम स्वापः स्यात्, और किं नाम संवेशः नाम स्वापः स्यात्, और प्रबोधः नाम
किं स्यात् उद्गमनं स्यात् तर्हि तयोः उभयोः व्यष्टिशरीरे स्थितस्य प्राणस्य व्यष्टिशरीर अवच्छिन्नस्य प्राणस्य रूपत्वे स्वापप्रयः शब्दसङ्कोचः तत्र न आश्रयणीयः इति न स्थितिप्रवृत्त्यादीनां प्रतिदेहव्यवस्थितप्राणविशेषाधीनत्वेन एकत्र तत्तद सर्वभूतसन्निवेश निवेशन उद्गमन हेतुत्वालाभात्। तो एकस्तु सर्वभूत तत्र देह परिमित प्राणवादिनः भवन्ति केचन जनादयः, ते असुराः भवन्ति। असुराः असुत्रिपयोगिनाम् उभयतोऽप्यसुखं भवतः अनपगतान्तकान्तनधिरूढगतात् भवतः। ननपगटान्तकादनधिरूढ। हाँ, जी अनपगतान्तकात् अन्तकः न अपगतः येषाम् अर्थात् मृत्योः स मृत्युमाप्नोति यः नानैव पश्यति। तत्र शरीरस्य शरीरावच्छिन्न प्राणमात्रवादिनः केचन भवन्ति। तेषां मते एवं एवं विधा आशंका वरं स्यात्, किन्तु यत्र सर्वभूतलय सर्वेषामेव भूतलय उत्पत्ति कारणत्वम् एकत्र समष्टि प्राणे संभवति इति चेत न असंकुचित सकल चेतना चेतन रूप सर्वकारण कारणत्वस्य प्राणे सर्वशरीरके परमेश्वर एव संभव। अर्थात व्यष्टि तेषां दिशा एवं प्रोक्तम यद्यपि अस्मदादीनां मते तु एक एव सूत्रात्मा लिंगशरीराभिमानी आब्रह्मस्तम्भ पर्यन्तान् व्याप्नोति स भवति सूत्रात्मा। सूत्रात्मनः सर्वव्यापकत्वात् सूत्रात्मानम् अधिष्ठाय यः परमेश्वरः वर्तते तस्य जगज्जन्मादि हेतुत्वे कापि बाधा नास्ति। प्राणस्थल्लिङ्गात् इत्यस्य अयमप्यभिप्रायः सिद्ध्यति। किन्तु अत्र ये देहपरिचिन्न प्रमाणवादिनः प्राणवादिनः प्राणात्मवादिनः तेषां मतम् उद्दिश्य पूर्वपक्षः उपस्थापितं यत् तस्य जगज्जन्मादिहेतुत्वं न सिद्ध्यति। तथापि ये यः सर्वव्यापकः असंकुचित सकल समष्टि प्राणे सर्वभूतलयोत्पत्ति कारणत्वम् एकत्र समष्टि प्राणे संभवति इति चेत न असंकुचित सकल चेतनाचेतन रूप सर्वरूप कारणत्वस्य प्राणे सर्वशरीरिके परमेश्वर एव संभवात्। तत्र परमेश्वर इव असंभवात् इति पाठः अपि समीचीनं। केवलं प्राणस्य तत्तत् शरीराभिमानिनः समष्टि प्राणः सूत्रात्मा लिंगशरीराभिमानी समष्टि प्राण एव व्यष्टिशरीरम् अधितिष्ठति तस्यैव जगज्जन्मादि हेतुत्वं तस्यैव सन्निवेशोद्गम तत एव सन्निवेशोद्गमः तस्मिन्नेव सन्निवेशः तथैव उद्गमः इति स्यात् चेत् तत् न सिद्ध्यति। कथं नहि यतो हि परमेश्वर इव तस्य व्यष्टिप्राणस्य जगज्जन्मादि हेतुत्वाभावात्। श्रवणं क्यों मुनि जी? जी स्वामीचरण। यदि न समुद्धरन्ति यतयो हृदि कामजटः तदासि स्वामीचरण। अस्तु उत्तरार्धे तत्र प्रोक्तम् असुत्रिपयोगिनः असुत्रिप ये केवलं प्राणमात्रे प्राणैकपर्यवसिता योगिनः उभयतोऽप्यसुखं भवतः। तत्र असुत्रिपयोगिनः केचन देह शरीर प्राणात्मवादिनः जिनादयः और ये केचन वैष्णवादयः अपि देहपरिमित प्राणाभिमानिनः भवन्ति। तेषां मतम् उद्दिश्य तन्निराकृतम्। अन्यत्र तु एक एव सूत्रात्मा लिंगशरीराभिमानी ब्रह्मांड व्यापकः सूत्रात्मा प्राणः तत् व्यष्टिशरीरम् अपि व्याप्नोति तस्य जगजन्मादि हेतुत्वं निरस्तम्। तत् प्राणे लिंगशरीरे यद्वा सूत्रात्मनि जगज्जन्मादि हेतुत्वं न भवति। तत्र पाठभेदे यत् प्रोक्तं जगज्जन्मादि परमेश्वर इव तदसंभवात्। यथा परमेश्वरे जगज्जन्मादि हेतुत्वं तथैव
सूत्रात्मनः जगज्जन्मादि हेतुत्वं संवेश लय हेतुत्वं न सिद्ध्यति। श्रवणम्। जी स्वामीचरण। अच्छा, अत्र असंकुचित सकल चेतना परमेश्वर एव संभवात्, परमेश्वर इव असंभवात्। प्राणावारिषयः इति श्रुतेः ज्ञातृत्व प्रतिपादक ऋषि शब्दानुरोधेन आत्मा वा इदमेक एवाग्र आसीत् इति श्रुत्यन्तरानुरोधेन यथा प्राण इत्यादिकरणे वक्ष्यमाणरीत्या परमेश्वर परत्वात्। तो प्राणस्य प्राणावारिषयः प्राण इति तर्ह्येव प्राणस्य स्पर्शात्मकत्वं क्वचिदेका गोष्ठी आसीत् रामचंद्र महाभागा। ऋषिपरम्परायाः तत्र व्याख्यानं चलति स्म। के भवन्ति ऋषयः, तेषां परम्परा तेषां कथं भवति, अस्माभिः स्पर्शपरम्परायाः तत्र उल्लेखः कृतः। ऋषीणां यत् अस्माभिः तर्पणं क्रियते तत्र तर्पणात् स्पर्शस्य वायुरात्मकत्वात् ये भरद्वाज प्रभृति वशिष्ठ प्रभृति नाम अन्वये अद्यावधिकः ईदृशः कोऽपि नास्ति यः ऋषिणा पूर्वपूर्वेण न स्पृष्टः। तत्र प्राणा वै ऋषयः सर्वव्यापकः प्राणात्मा सूत्रात्मा वा तेषामेव ऋषित्वं यद्वा गमनत्वात् री गत्यर्थधातुः वायोः च गमनशीलत्वात् प्राणस्य वायुवात्मकत्वात् ऋषीणां और वायोः च स्पर्शतन्मात्रत्वात् स्पर्शनेनैव सर्वेपि ये यस्य अन्वये उत्पन्नाः यस्य ऋषेरन्वये उत्पन्नाः स तेन स्पृष्टः स च अग्रे अन्यान् स्पृक्षति। एवं स्पार्शन परंपरातः सर्वेपि ऋषयः इहापि वर्तमानाः अत एव तेषां तर्पणादिकं शास्त्रसम्मतं वर्तते। क्यों जी बॉबी भट्ट जी? जी स्वामीचरण। प्राणावारिषय इति श्रुतेर्ज्ञातृत्व प्रतिपादक ऋषि शब्दानुरोधेन आत्मा वा तत्र ज्ञातृत्व प्रतिपादक ऋषि शब्दानुरोधेन आत्मा वा इदमेक एव ग्रासीत इति श्रुत्यन्तरानुरोधेन यथा प्राण इत्यादिकरणे वक्ष्यमाणया रीत्या परमेश्वर परत्वात् प्राणादेव खलुमानि इत्यादि श्रुतेः अपि अन्नादिपर्यायगतवाक्यान् वाक्यानामिव आनन्दरूपस्य परब्रह्मणः कारणत्वैव तात्पर्यात्। तस्मात् सर्वजगत् प्रकृतित्व अवधारणोपब्रह्मत प्रतिपादयिषित् चेतनत्वलिंगेन प्राणश्रुतिबाधात् प्राणः परमेश्वर इति सिद्धम्। तर्ह्येव नमस्क्रियते। प्राणस्य चेतनत्वे सति कः श्रुत्यन्तरे नमस्कारः कथं क्रियते? नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि। शान्तिपाठे वर्तते न वा? यदि अचेतनं कः नाम नमस्कुर्यात्? प्राणस्यैव तत्र नमस्ते वायो। आकाशस्य वर्तितया इति इत्यादि भाष्यस्य अयमर्थः। आकाशस्य भूतान्तरवर्तितया सर्वशब्देन ग्रहणं। सर्व इति सर्वपदे संकोचः प्राणादीनां यदि सर्वाणि खलुवानि भूतानि जायन्ति इति सर्वोदस्य संकोचः मा भूत् इति कृत्वा आकाशस्य आकाशो अवकाशः अवकाशः सर्वव्यापकः सर्वव्यापकस्य आकाशस्य सर्वपदेन उल्लेखे कृते सति सर्वपदस्य संकोचः न प्रसज्यते। आकाशस्य भूतान्तरवर्तयिषे शुद्ध मिश्र मलिन प्रपंचान्तर्गतस्य त्रिविधस्य अपि आकाशस्य भूतान्तरभूततया सर्वशब्देन ग्रहणात् तदन्तरभावे सर्वभूतोत्पत्तिः कुतश्चित् अपि एकस्मात् आकाशात् न संभवति किन्तु आत्मन आकाश इति श्रुतेः।
तत्र आकाशस्य त्रैविध्यं यः अस्माभिः विचारितं प्राकाशस्य त्रैविध्ये सति एकस्मादाकाशस्य सर्वभूतात्मकत् सर्व समेषामेव भूतानां जगज्जन्मादि हेतुत्वं न सिद्ध्यति इति शङ्कां विधाय तदनन्तरं तस्य निराकरणं क्रियते। किन्तु आत्मना आकाशे चेत् परमेश्वरादेव इति परमेश्वरादेव इति अपि अङ्गीकरणीयम्। आकाशग्रहणम् अत्र वायुवादिकस्यापि उपलक्षणम्। आकाश तत्र यथा आकाशस्य स्वातन्त्र्येण जगज्जन्मादि हेतुत्वं नास्ति, ब्रह्मलिङ्गत्वात् एव तत्र जगज्जन्मादि हेतुत्वं भवति, एवम् अन्येषु अपि महाभूतेषु अग्न्यादिषु अपि एवमेव ऊहनीयम्। आकाशवत् त्रिविधं पृथिव्यादिकं प्रति अपि कस्यचित् आकाशस्य कारणत्वं न सम्भवति इत्यस्य हेतोः अविशिष्टत्वात् प्रथमं सृज्यवाचित्वात् आकाशपदं सर्वोपलक्षणत्वेन उपात्तं भाष्यान्तराणि निगतव्याख्यानि। तत्र भाष्यान्तस्य विषये सर्वेषामेव भाष्यकृतां पृथक् पृथक् मतान्तराणि सन्ति। तदग्रे तस्य केषां रामानुजभाष्यम् आकाशस्तल्लिङ्गा तदेव प्राणः विषयवाक्य पूर्वपक्षसिद्धान्तादिकं प्रायः पुरोवदेव नास्ति वैलक्षण्यं न पृथक् प्रपञ्चते। अत्र अस्मदादीनां मते अस्य लोकस्य का गतिरिति उवाच सर्वाणि हवा भूतानि आकाशादेव समुपपद्यन्ते। तो तत्र लोकवेदयोराकाशशब्दस्य भूताकाशे प्रसिद्धतरप्रयोगदर्शनेन ब्रह्मणि गौणत्वस्य आश्रयणीयत्वेन मुख्यार्थसम्भवे गौणार्थग्रहणस्य ग्रहणस्य अन्याय्यतया भूताकाशस्यापि वायुवादिक्रमेण कारणस्योत्पत्त्या जायस्त्वपरायणस्त्वयोरपि भूयान्तरापेक्षया अस्मिन् भूताकाशे उपपद्यमानतया च आकाशशब्देन भूताकाशम् एव अविधीयत इति पूर्वपक्षः। तत् निराकृत्य युक्तिभिः सिद्धान्तस्तु आकाशादेव इत्यवधारणात् सर्वाणि इति भूतविशेषणस्य स्वारस्यात् भूतोत्पत्तिलयकारणत्वस्य मूलकारणे ब्रह्मण्येव उपपद्यते। अनापेक्षिकयोः जायस्तुपरायणद्वयोः अपि परमात्मनि एकस्मिन्नेव उपपन्नतरत्वात् भूयसीनां ब्रह्मलिङ्गश्रुतीनाम् अनुग्रहाय एकस्य आकाशश्रुतेर्बाधस्य युक्तत्वात् आकाशशब्देन ब्रह्मैव अत्र उद्गीते उपास्यतया अविधीयत इति आकाशः आकाशशब्दवाच्यः परमात्मा एव तल्लिङ्गात् तस्य ब्रह्मणः समस्त महाभूतसृष्ट्यादिकस्य लिङ्गस्य अस्मिन् वाक्ये दृष्टत्वात् इति भगवान् भाष्यकारः भगवत्पादमतम्। अत एव प्राणः तत्र रामानुजमतेऽपि यस्य उपब्रह्मणं नास्ति यथावत् एव तत्र अनुदितम्। श्रीकण्ठाचार्यमते किञ्चित् भेदः वर्तते। विषयवाक्यपूर्वपक्षसिद्धान्तादिपूर्वकं प्राणाकाशशब्दाभ्यां परमेश्वरे एव प्रतिपाद्यत। केवलं श्रीकण्ठाचार्येण अत्र उभयोः प्राणस्कल्लिङ्गात् आकाशस्कल्लिङ्गात् उभयोः अधिकरणयोः युगपत् एव समावेशः कृतः। अस्योपरि मन्ये आनन्दतीर्थमते आकाशस्तल्लिङ्गात् अस्मिन् अधिकरणे विषयवाक्य संशयादिकं समानमेव। आकाशशब्दवाच्यो विष्णुरेव न प्रसिद्धाकाशः कुतः तल्लिङ्गात् छान्दोग्यश्रुत्याकाशे परोवरीयस्त्वादिरूप विष्णुलिङ्गस्य श्रवणात् इत्यर्थः। ज्योतिरधिकरणं श्वः अध्येष्यावः। विपठ्यतां बालक। पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गं चिद्व्योमस्फारनाद रुचिविसरलसद्बिन्दुवक्त्रोन्विमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृतोङ्कारशुण्डक्त्यादृक् दन्त्यास्यूयं हठात्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः।
तो जाड्यम जगतो नैसर्गिको धर्मः तदुपादान भूता चित्शक्तिस्तु जाड्य परिपंथिनी। प्रथमे अस्य पूर्वोत्तरे त्वं तु वम्ब त्वं तु जाड्य परिपंथिनी स्मृता या विभासी सकृत अर्थमंडले। तो अर्थात जाड्यम जगतो नैसर्गिको धर्मः तत्र जगत्तिति पदेन जड्यः मेयजातं जडं जडत्वात् घटादिवत् परिचिन्नत्वात् मेयत्वात् घटादिवत्। तो जाड्यस्य जगतो नैसर्गिको धर्मः तदुपादानभूता चितिशक्तिस्तु जाड्य परिपंथिनी जाड्य प्रतियोगिनी जाड्यम निरसते। तो तत्र जाड्य परिपंथिनी चैतन्यस्य जाड्य परिपंथिनी चिदात्मिका चित्शक्ति कथम व्याप्त्या व्याप्त्या घटपटादीनाम् अज्ञानाकारम् आवरणं भङ्क्त्वा तेन ऐक्यं गताः सा अयं घटः इत्यादि प्रमायाः हेतुर्भवति अतएव भवति जाड्य परिपंथिनी। और लौकिक संदर्भे तो ये सरस्वती भवती एव जाड्य शुक्लाम ब्रह्म विचार सार परमाम किं वर्तते बहुयोटि शुक्लां ब्रह्म विचार सार परमा माध्यम जगज्जापनिं वीणा पुस्तकधारिणीं वेदां जाड्यन्धकारापां जाड्यांधकारापः अंधकारः भवति जाड्यम और विद्यायाः प्रकाशात्मिका स्वप्रकाशात्मिका संवित भवति विद्या सरस्वती तो सा च जाड्य परिपंथिनी अंधकार यथा सूर्यः प्रकाशः अंधकारस्य परिपंथी एवमेव भगवती त्वं तु जाड्य परिपंथिनी। तो एवं परिपंथिनी इति उक्तं पंचपञ्चाशत्तमे श्लोके तद उपपादयिषु उपपादयितुं तयोः स्वरूपभेदं दर्शयति। इदानीं चिज्जडयोः प्रमात्रप्रमेयो दृगदृश्ययोः कः भेदः इति अस्मिन् खट्पञ्चाशत्तमे श्लोके व्याख्यायते। विश्वमेतदितियाहमित्यसौ विश्वमेततीयाहमित्यसौ कामरूपविरहेण निश्चिता नामरूपविरहेण निश्चिता सा त्वमम्ब न बिभर्षि भास्यताम् सा त्वमम्ब न बिभर्षि भाष्यताम् आत्मनो यदसि धर्म ईशितुः। भात्मनो यदसि धर्म ईशितुः। अस्य पदसंगतिः एवं भवति यतो हि भवती भाष्यतां न बिभर्षति भाष्यतां कदानीमपि प्रमेय कूटौ भगवत्याः चितिशक्तेः अवतारः न भवति प्रमेयात्मिका न भवति। तर्हि एव देवैः तत्र किं प्रार्थितं कासितं महादेवीति तन्न शशाक आदातुं स तस्मिन्नेवाकाशे तिरोदधे। अर्थात भास्यतां न विभर्षि कदानीमपि प्रमेयाकारतां भवति न प्राप्नोति। कथं न प्राप्नोति भात्मनो यदसि धर्म ईशितुः ईशितुः धर्मः भात्मनः ईशितुः धर्मभूता भवति। यथा वह्नेः दाहकत्वशक्तिः ततः भिन्नं नास्ति न भिन्नाः अभिन्ना वा तदैव संविदात्मनः संवितशक्तिः संविदात्मनः परमेशितुः संवितशक्तिः परमेश्वरात् अविनाभावभूता अयमेव भारूपस्य सुप्रकाशात्मरूपस्य सुसंविदाकारस्य परमेश्वरस्य शक्तिभूता भवति भास्यतां प्रमेयाकारतां कदानीमपि न प्राप्नोति। तर्हि विश्वं किं यत् प्रमेयताकारं कारताम् आपन्नः तस्य का स्थितिः तस्य तत्कथं भवति विश्वमेतदितियाहमित्यसौ नामरूपविरहेण निश्चिता। तो विश्वस्मिन् किं भवति नाम संपूर्णे विश्वप्रपञ्चे नाम रूप अस्ति भाति प्रियम् एवं पंचविधा प्रकृतिर्भवति। तो नाम रूप विरहेण सा विश्वं कथं निश्चिता याहम् इत्यसौ नाम रूप विरहेण निश्चिता। एतद् विश्वं यत् किमपि विश्वे नामरूपवत् यद्भवति अहं चितिशक्तिस्तु नामरूपविरहेण असौ इति तदभिन्ना इति निश्चिता निश्चयवती।
भवत्याः अहमेव वात इव प्रवाम्यारभमाणा बहुनानि विश्वा वर्तते ऋग्वेदे। अहमेव वात इव प्रवाम्यारभमाणा प्रवामि आरभमाणा बहुनानि विश्वा। इदानीं तत्र प्राणस्य एव यत् प्रोक्तं तत्र प्राणस्य स्वातन्त्र्येण केवलं प्राणस्य एव जगज्जन्मादिहेतुत्वं सन्निवेश लयात् लयोदगमौ प्राणस्य एव न भवतः तत् कस्य भवति तत्तत् रूपेण प्राण इवकारेण प्राणवत् भगवती चित्शक्ति स्पन्दन रूपा भगवती यदानीं प्राणादिरूपेण स्वात्मानं बिभरति तदानीमेव भवति जगज्जन्मादि हेतुः। वात इव प्रवामी आरभमाना भुवनानि विश्वा। भुवनानां तु विश्वं किं नाम रूपवत्। विश्वस्मिन् केवलं नाम रूप व्यतिरिक्तं किमपि नास्ति। विश्वं नाम शाब्दी सृष्टिर्भवति आर्थिक सृष्टिर्वा भवति उभयोः ऐक्यं वा भवति पार्थक्यं वा भवति नामरूपयोः। तो एवं नामरूपात्मकं विश्वं तत्र नामरूपे नामरूपविरहेण रूपयोः व्यावर्तने व्यावर्तिते सपि असौ इति तद्भिन्नेन निश्चिता। किमवशिष्यते अस्ति भाति प्रिय अर्थात सत् चिद आनंदात्मिका भगवती एव तावत् अवशिष्यते। तो भगवत्याः विश्वात्मकत्वम् एवं तांत्रिकरीत्या एवं सिद्ध्यते। सकारः तत्र भवति प्रथमः अहमर्थभूत संपूर्णं विश्वं शक्तिबीजे समाविष्टं वटधान्यकणिकावत्। वटधान्यकणिकायां विश्वं समाविष्टं पृथिवीम् आरभ्य मायापर्यन्तं मायां यद्वा मायापर्यन्तं मायामारभ्य शक्तिपर्यन्तं तदनन्तरं भवति उभय। तो मायापर्यन्तं भवति सदंशः शक्तिपर्यन्तं भवति चिदंशः ततः उपरि भवति शिवांशः अर्थात् आनन्दांशः। तो संपूर्णं सच्चिदानंदात्मकं विश्वम अस्ति भाति और प्रियात्मकम अस्ति भवति सदंशः भाति भवति भाति किं भवति चिदंशः और प्रियं भवति सुखांशः आनंदांशः। तो एवं सच्चिदानंदात्मिका भगवती एव नामरूपात्मकं नामरूपे नामरूपादि नामरूपात्मिका भूत्वा विश्वं बिभर्ति। यदि नामरूपे व्याव्रियेते तर्हि किम् अवशिष्यते अस्ति भाति प्रियं सच्चिदानन्दरूपिणी भगवती एव अवशिष्यते इत्येवस्य श्लोकस्य पदसंगति अभिप्रायः। हेयं यातुं विश्वमेतदिति विश्वं नामरूपवत् इति अहं चिति शक्तिः चितिस्तु नामरूपविरहेण असौ इति तद्भिन्नत्वेन तद्भिन्ना इति निश्चयवती सा त्वं नामरूपविरहेण नामरूपविरहात् अजडा भास्यतां न विभर्षि किन्तु स्वप्रकाशाभासरूपेण। तत्र नामरूपम् अन्तरेण विनामरूपाणां वैधुर्ये सति अपि विरहे सति अजडा अर्थात् चिदात्मिका भास्यते किन्तु तन्न किन्तु स्वप्रकाशभारूपेणैव एवं भवति। यहापि ये तत्र तटस्थलक्षणयाः अत्र निराकरणं क्रियते। नामरूपात्मकं विश्वं यद्भवति तत्र रूपयोः व्यावर्तने कृते सति अस्ति भाति प्रिय इति रूपेण भवति अवशिष्टाः तन्न नामरूपयोः व्यावर्तने नैव भवत्याः चिदात्मकस्य स्वरूपस्य तत्र आविष्कारः न भवति किन्तु स्वप्रकाशभारूपेणैव चितिशक्तिर्भारूपत्वेन भवति भासमानः। यौनम् क्यों जी शिवम मणि जी अस्य भावः अधिगतं न वा? जी पामजनाधिगतं। यद् यस्मात् कारणात् भातमनः स्वप्रकाश भारूपस्य ईशितुः परमेश्वरस्य त्वं शक्तिरूपो धर्मः असि। तो तत् कथं भवति कथमेतद् यत् नाम रूप व्यावर्तनम् अन्तरेणापि भवति स्वप्रकाशात्मना चित्शक्तिरूपिणा चित्शक्तिरूपात्मिकया चित्शक्तिरूपा भवति अवश्य चित्शक्तिरूपा भासमाना भारूपेण ज्ञप्तिमात्ररूपा भवति अवशिष्टा। तत् कथं भवति ज्ञप्तिमात्ररूपा
रूपेण भवति विराजमानः तत् कथं भवति यतो हि भवति स्वप्रकाशात्मनः स्वसंविदाकार कारात्मनः परमेश्वरेण अविनाभावभूत तस्य परमेश्वरस्य शक्तिरूपो धर्मः भवति अत एव भवत्याः एवं नामरूपयोः व्यावर्तने सति वा असति वा सदैव नित्यमलुब्दृक्शक्तिधामरूपेण यद्वा सदैव सततोदिता भगवती वर्तते यतो हि न हि धर्मो धर्मी धर्मात् व्यतिरिच्यते वह्निलौष्ण्यप्रकाशाभ्यां व्यतिरिच्यत इति भातमन ईशितुर्धर्मभूता शक्तिरपि भात्मिका एव भाष्यताम् तस्य शक्तिर्न भवति ये न विवर्षि भाष्यतां कदानीमपि भवति भाष्यतां प्रमेयकूटौ भवत्यावतारः न भवति कथं न भवति यतो हि प्रमेयकूटौ अनवतीर्णस्य स्वप्नहिम्नि अवस्थितस्य स्वप्रकाशात्मना अवस्थितस्य परमेश्वरस्य शक्तिभूता धर्मभूता भवति सम्प्रति ईश्वरे स्थितस्तस्य जगतः स्वरूपेण निर्निरुक्तिकत्वे जडत्वे भाष्यत्वे च सति अपि चिद्रूपेण कारणात्मना भारूपत्वम् अग्रिमे श्लोके किमुच्यते ईश्वरे स्थितस्य तत्र जगतः स्थितिः क्व भवति ईश्वरे कथं भवति मयूराण्डरसन्यायेन सत्त्वेन निर्वाच्यत्वं वजडत्वं च इति युगमेन प्रतिपादयन्नाह भादृक्स्मृतिवियुक्तमीश्वरे भावदृक्स्मृतिवियुक्तमीश्वरे भावदृक्स्मृतिवियुक्तमीश्वरे शून्यरत्नमवलम्ब्य शून्यरत्नमवलम्ब्य पुद्गुलं निर्निरुक्तिकमिदं जगत्स्थितम् निर्निरुक्तिकमिदं जगत्स्थितं चिल्लयोर्ध्वपदगात् न तत्तथा चिल्लयोर्ध्वगपथान्न तत्तथा चिल्लयोर्ध्वगपथात् न तत्तथा अच्छा पथगात् ऐसे पाठभेदा भवस् चिल्लयोर्ध्वगपथात् न तत्तथा चिल्लयोर्ध्वगपथान्न तत्तथा शान्ततां भजदनाश्रितं पदम् शान्ततां भजदनाश्रितं पदं शक्तिमात्रजगदेकसदमयत् शक्तिमात्रजगदेकसद्मयत् निर्मलज्वलनशौचवज्जगत् निर्मलज्वलनशौचवज्जगत् तत्र हि त्विषि निमज्जितं त्वया तत्र हि त्विषि निमज्जितं त्वया तत्र पूर्यते गलति चेति व्युत्पत्त्या पुद्गलं शरीरं सूक्ष्मशरीरम् भावदृक् स्मृतिवियुक्तम् ईश्वरे यदानीं शून्यरत्नवलम्ब्य पुद्गलं निर्निरुक्तिकमिदं जगत् स्थितं चिल्लयोर्ध्वगपथात् न तत्तथा जगतः ईश्वरे कीदृशी स्थितिर्भवति इत्यस्मिन् युग्मके निरूपितम् अस्य व्याख्यानं श्वः ध्येष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय परमात्मा ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घन स्वात्म परमात्मा तल सीजन 4 के काल से